श्री गणेशाय नमः। अथ श्री नवदुर्गास्तुतिः। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्या प्रशस्ता जगदम्बिका सा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरम्। तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां। सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे शत्रुसंहारकारिणीं। पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरम्। कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां। कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं। वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं। सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां शङ्खचक्रगदा पद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्या प्रशस्ता जगदम्बिका सा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरम्। तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां। सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे शत्रुसंहारकारिणीं। पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरम्। कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां। कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं। वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं। सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां शङ्खचक्रगदा पद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्या प्रशस्ता जगदम्बिका सा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरम्। तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां। सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे। शत्रुसंहारकारिणीं पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरं कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां शङ्खचक्रगदा पद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्याप्रशस्ता जगदम्बिकाशा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरं तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे शत्रुसंहारकारिणीं पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरं कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां शङ्खचक्रगदा पद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्याप्रशस्ता जगदम्बिकाशा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरं तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे शत्रुसंहारकारिणीं पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरं कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां। शङ्खचक्रगदापद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्याप्रशस्ता जगदम्बिका सा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरम्। तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां। सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे शत्रुसंहारकारिणीं। पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरम्। कात्यायनीं महादेवीं शार्दूलोपरिसंस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां। कृष्णां दिगम्बरीं वन्दे गर्दभोपरि संस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं। सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां शङ्खचक्रगदापद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्याप्रशस्ता जगदम्बिका सा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरम्। तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां। सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे शत्रुसंहारकारिणीं। पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरम्। कात्यायनीं महादेवीं शार्दूलोपरि संस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां। कृष्णां दिगम्बरीं वन्दे गर्दभोपरि संस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं। सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां शङ्खचक्रगदापद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्याप्रशस्ता जगदम्बिका सा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरम्। तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां। सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे। शत्रुसंहारकारिणीं पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरं कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां शङ्खचक्रगदा पद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्याप्रशस्ता जगदम्बिकाशा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरं तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे शत्रुसंहारकारिणीं पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरं कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां शङ्खचक्रगदा पद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्याप्रशस्ता जगदम्बिकाशा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरं तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे शत्रुसंहारकारिणीं पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरं कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां। शङ्खचक्रगदापद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्याप्रशस्ता जगदम्बिकाशा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरम्। तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां। सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे शत्रुसंहारकारिणीं। पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरम्। कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां। कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं। सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां शङ्खचक्रगदापद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्याप्रशस्ता जगदम्बिकाशा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरम्। तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां। सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे शत्रुसंहारकारिणीं। पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरम्। कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां। कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं। सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां शङ्खचक्रगदापद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्याप्रशस्ता जगदम्बिकाशा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरम्। तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां। सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे। शत्रुसंहारकारिणीं पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरं कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां शङ्खचक्रगदा पद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्याप्रशस्ता जगदम्बिकाशा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरं तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे शत्रुसंहारकारिणीं पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरं कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां शङ्खचक्रगदा पद्मधरां वन्दे यशस्वनीं। शैले वसन्ति परमेश्वरस्य प्रिया शिवानी गिरिराजपुत्री विद्याप्रशस्ता जगदम्बिकाशा चाद्या नमस्ते खलु शैलपुत्री। शङ्खेन्दुकुन्दशङ्कासां कमण्डलूधरां शिवां चाक्षमालाधरां वन्दे ब्रह्मचारिणी मातरं तप्तकाञ्चनवर्णाभां पूर्णचन्द्राननत्रयां चन्द्रघण्टामहं वन्दे क्रूरदृष्टिसमन्वितां सुराकुम्भधरां रौद्रीम् अष्टबाहुसमन्वितां हरिसिद्धामहं वन्दे शत्रुसंहारकारिणीं पद्मपुष्पधरां गौरीं महासिंहोपरि स्थितां स्वाङ्के स्कन्दधरां वन्दे सर्वाणीं स्कन्दमातरं कात्यायनीं महादेवीं शार्दूलोपरिशस्थितां महाखड्गधरां वन्दे चारुनेत्रत्रयान्वितां कृष्णां दिगम्बरीं वन्दे गर्दभोपरिशस्थितां चतुर्भुजां त्रिनेत्रां च कालरात्रिं भयङ्करीं वृषारूढां महागौरीं त्रिशूलाभयधारिणीं कटाक्षविशिखोपेतां वन्दे कल्याणकारिणीं सिद्धिदात्रीं त्रिनेत्रां च पद्मस्थां किरीटोज्ज्वलां। शङ्खचक्रगदापद्मधरां वन्दे यशस्वनीम्।